सर्वेभ्यो नमस्कारः। पीताम्बरं करविराजितशङ्खचक्रकौमोदकी सरसिजं करुणासमुद्रं राधासहायमतिसुन्दरमन्दहासं वातालयेशमनिशं हृदि भावयामि। त्रयोदशं दशकं द्वितीयः श्लोकः। स मायावी विष्णुर्हरति भवदीयां वसुमतीं प्रभो कष्टं कष्टं किमिदमिति तेनाभिगतितः नदन् क्वासौ क्वासाविति स मुनिना दर्शितपथो भवन्तं सम्प्रापद्धरणिधरमुद्यन्तमुदकात्। पदच्छेदः। सः मायावी विष्णुः हरति भवदीयां वसुमतीं प्रभो कष्टं कष्टं किम् इदम् इति तेन अभिगतितः नदन् क्व असौ इति सः मुनिना दर्शितपथः भवन्तं सम्प्रापत् धरणिधरम् उद्यन्तम् उदकात्। अन्वयः। प्रभो सः मायावी विष्णुः भवदीयां वसुमतीं हरति कष्टं कष्टम् इदं किम् इति तेन अभिगतितः सः क्वासौ क्वासौ इति नदन् मुनिना दर्शितपथः धरणिधरम् उदकात् उद्यन्तं भवन्तं सम्प्रापत्। अथ हिरण्याक्षं प्रति श्रीनारदमहर्षेः वचांसि वर्णयति। तेन अभिगतितः तेन कथितः सः असुरः। केन अभिगतितः? नारदमहर्षिणा अभिगतितः सः असुरः। मुनेः कथनं किमासीत्? हे प्रभो, सः मायावी विष्णुः भवदीयां वसुमतीं हरति कष्टं कष्टम् इदं किम् इति। हे प्रभो, हे स्वामिन्, हे सर्वनियन्तः। इयं सम्बोधना असुरविषयिणी। नारदः असुरम् उद्दिश्य सम्बोधयति। हे प्रभो, सः मायावी विष्णुः, सः भगवान् मायावी। माया अस्य अस्ति इति मायावी, इतरातिशायि मायावान् इति भावः। विष्णुः सर्वव्यापी विष्णुः भवद्भिया वराहव्याजेन आत्मानम् आच्छाद्य सः विष्णुः भवदीयां वसुमतीं भवत्सम्बन्धिनीं वसुमतीं भूमिं वसूनि धनरत्नानि सन्ति अस्याः इति वसुमती भूमिः भवदीयां वसुमतीं सः मायावी विष्णुः हरति अपहरति। लोके सर्वमपि भवान् जितवान्, भवानेव सर्वेषाम् अधिपः, तस्मात् सर्वमपि भवदीयमस्ति, भवत्सम्बन्धि अस्ति। भवता हिरण्याक्षेण असुरेण खलु रसातले वसुमती स्थापिता इति वसुमत्याः भवत्सम्बन्धिता हिरण्याक्ष सम्बन्धिता अत्र बोध्या। भवदीयां वसुमतीं हरति सः अपहरति। हृञ्हरणे इत्यस्मात् लट्लकारे परस्मैपदे प्रथमपुरुष एकवचनं रूपम्। कष्टं कष्टम् इदं किम् अत्यर्थं कष्टसूचनाय दुष्प्रयोगः इति अनेन प्रकारेण तेन श्रीनारदमहर्षिणा अभिगतितः अभिमुखं कथितः गदितः सः हिरण्याक्षः दैत्यहतकः असुरः। सः नारदवचनं श्रुत्वा किं कृतवान्? क्व असौ कुत्र सः विष्णुरिति क्रोधाधिक्यसूचनाय अत्र द्विरुक्तिः। कुत्र सः विष्णुरिति नदन् अव्यक्तं शब्दं कुर्वन्, नद् अव्यक्ते शब्दे शत्रन्तं रूपम् इति नदन् मुनिना दर्शितपथः श्रीनारदमहर्षिणा दर्शितपथः। मुनिः मननशीलः, अत्र दैत्यहननोपायस्य मननशीलः इति यावत् तेन मुनिना दर्शितपथः दर्शितः पन्थाः यस्य सः दर्शितपथः प्रदर्शितमार्गः नारदेन प्रदर्शितमार्गः सः असुरः कुत्र विष्णुः इति पृष्ट्वा भगवन्तं सम्प्रापत् भवन्तं सम्प्रापत् भगवतः विष्णोः समीपं प्राप्तवान्। भगवत्प्राप्त्यर्थं
नारदेन दर्शितपथः सः भगवतः समीपं प्राप्तवान्। कीदृशं भवन्तं सम्प्रापत्? धरणिधरं। धरणिः भूमिः, धरति इति धरः, धरणेः धरं। भगवतः वराहमूर्तेः दंष्ट्राग्रे आसीत् किल भूमिदेवी, अतः धरणिधरः भगवान्। धरणिधरः पर्वतोऽपि। अनेन उदकात् उद्यतः भगवतः पर्वतसादृश्यमपि सूचितम्। धरणिधरं पुनः उदकात् उद्यन्तं भवन्तम्। उदकात् जलात्, प्रलयजलात् उद्यन्तम् उद्गच्छन्तं भवन्तं श्रीवराहमूर्तिं सः असुरः सम्प्रापत्, प्राप्तवान्, समीपं प्राप्तवान्। सः असुरः भवन्तं सम्प्रापत्। सम्प्रा इत्युपसर्ग द्वयपूर्वकात् आप्ल व्याप्तौ इत्यस्मात् लुङ्लकारे परस्मैपदे प्रथमपुरुष एकवचनं सम्प्रापत्। मायावी सः विष्णुः भवदीयां भूमिम् अपहरति इदं किम् इति श्रीनारदमुनिना अभिमुखं गदितः हिरण्याक्षः क्रोधाधिक्येन क्वासौ क्वासौ इति अव्यक्तं शब्दं कुर्वन् नारदमुनिना एव दर्शितमार्गः सन् प्रलयजलात् उद्गच्छतः पर्वताकारस्य श्रीवराहमूर्तेः समीपं प्राप्तवान्। स मायावी विष्णुर्हरति भवदीयां वसुमतीं प्रभो कष्टं कष्टं किमिदमिति तेनाभिगदितः नदन् क्वासौ क्वासाविति स मुनिना दर्शितपथो भवन्तं सम्प्रापद्धरणिधरमुद्यन्तमुदकात्। ॐ सर्वे भवन्तु सुखिनः, सर्वे सन्तु निरामयाः, सर्वे भद्राणि पश्यन्तु, मा कश्चित् दुःखभाग् भवेत्। ॐ शान्ति शान्ति शान्तिः। हरिः ॐ श्रीगुरुभ्यो नमः। हरिः ॐ। धन्यवादः।